नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य त्रयोविंशः पाठः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 10 श्लोकान् पठामि। रावणस्यापि रामास्तो भित्त्वा हृदयमाशुगः विवेश भुवमाख्यातुम् उरगेभ्य इव प्रियम् वचसैव तयोर्वाक्यम् अस्त्रमस्त्रेण निघ्नतोः अन्योन्यजयसंरम्भो ववृधे वादिनोरिव विक्रमव्यतिहारेण सामान्याभूद्द्वयोरपि जयश्रीरन्तरावेदिर्मत्तवार्णयोरिव कृतप्रतिकृतप्रीतैः तयोर्मुक्तां सुरासुरैः परस्परशरव्राताः पुष्पवृष्टिं न सेहिरे अयः शङ्कुचितां रक्षः शतघ्नीमथ शत्रवे हृतां वैवस्वतस्यैव कूटशाल्मलिमक्षिपत् राघवो रथमप्राप्तां तामाशां च सुरद्विषाम् अर्धचन्द्रमुखैर्बाणैः चिच्छेद कदलीसुखम् अमोघं सन्दधे चास्मै धनुष्येकधनुर्धरः ब्राह्मम् अस्त्रं प्रियाशोकशल्यनिष्कर्षणौषधम् तद्व्योम्नि शतधा भिन्नं ददृशे दीप्तिमन्मुखम् वपुर्महोरगस्येव करालफणमण्डलम् तेन मन्त्रप्रयुक्तेन निमेषार्धादपातयत् स रावणशिरः पङ्क्तिमज्ञातव्रणवेदनाम् बालार्कप्रतिमेवाप्सु वीचिभिन्नापतिष्यतः रराजरक्षः कायस्य कण्ठच्छेदपरम्परा। अस्माभिः पूर्वं रामस्य बाणाः रावणेन रावणस्य च बाणाः रामेण हताः रामस्य वाक्यानि रावणेन रावणस्य वाक्यानि च रामेण हतानि इति सर्वः विषयः दृष्टः अस्ति। इदानीम् अग्रे गच्छामः। फ्रॉम 93rd श्लोका onwards अग्रे प्रायेण 5-6 वा श्लोकेषु राम-रावणयोः युद्धस्य वर्णनं कृतम् अस्ति। So starting with 93, 94, 95, 96, 97, 98. This is all description of the war, and in 99th shloka Ravana dies. So agre panchasu षट्सु वा श्लोकेषु सर्वत्र युद्धस्य अत्र वर्णनमस्ति। प्रारभामहे। रघुवंशस्य 12 सर्गस्य 93तमः श्लोकः। विक्रमव्यतिहारेण सामान्याभूद्वयोरपि जयश्रीरन्तरावेदिर्मत्तवार्णयोरिव। पदच्छेदः। विक्रमव्यतिहारेण सामान्या अभूत् द्वयोः अपि जयश्रीः अन्तरावेदिः मत्तवार्णयोः इव। किं क्रियापदम्? अभूत्। सामान्या अभूत् द्वयोः अपि। अभूत् इति लुङ्-लकारस्य भूधातोः प्रथमपुरुषैकवचनम् अभवत् इति अर्थः अस्ति। का अभूत्? जयश्रीः, विजयलक्ष्मीः, विक्ट्री अभूत्, अभवत् इति अर्थः। जयस्य इत्युक्ते विजयस्य, श्रीः इत्युक्ते लक्ष्मीः इति जयश्रीः। अत्र विशेषः अस्ति जयश्री इति दीर्घ ईकारान्त प्रातिपदिकम्, तस्य प्रथमैकवचनं जयश्रीः इति भवति। अस्य शब्दस्य रूपाणि भिन्नानि सन्ति। नदी शब्दसदृशानि रूपाणि न भवन्ति। जयश्री इति शब्दस्य रूपाणि श्री शब्दसदृशानि भवन्ति। सो यू हैव श्रीः, श्रियौ, श्रियः, श्रियं, श्रियौ, श्रियः, श्रिया, श्रीभ्याम् एंड सो ऑन। तथैव जयश्रीः, जयश्रियौ, जयश्रियः, जयश्रियं, जयश्रियौ, जयश्रियः, जयश्रिया इत्यादीनि अत्र रूपाणि भवन्ति। अतः श्री शब्दसदृशानि अत्र रूपाणि भवन्ति। अतः एव प्रथमैकवचनं जयश्रीः इति प्रयुक्तम् अस्ति। एतादृशी जयश्रीः इत्युक्ते विजयलक्ष्मीः किम् अभवत्? द्वयोः अपि अन्तरा सामान्या। अत्र निर्देशः अस्ति अन्तरा द्वयोः अपि सामान्या।
कः अर्थः? So let me first explain this and we can see the word by word meaning. द्वयोः इत्युक्ते रामरावणयोः अन्तरा इत्युक्ते मध्ये सा सामान्या अभवत् इत्युक्ते the victory was neither completely in Rama's side nor it was completely on the Ravana's side. It was common in between. In other words, किञ्चित् समयं यावत् रामस्य जयः भवति इति दृश्यते स्म, किञ्चित् समयं यावत् रावणस्य जयः भवति इति दृश्यते स्म इति अत्र आशयः। द्वयोः इत्युक्ते रामरावणयोः मध्ये सामान्या, सामान्या समाना इत्येव सामान्या स्वार्थे शय प्रत्ययः अस्ति। इयं विजयलक्ष्मीः साधारणी अभवत् इत्युक्ते द्वयोः इत्युक्ते रामस्य रावणस्य च पराक्रमः समानः आसीत्। अतः विजयलक्ष्म्याः कृते रामः अपि विशेषः नासीत्, रावणः अपि विशेषः नासीत्। सा रामं रावणं च समानरूपेण दृष्टवती इत्युक्ते न सर्वदा सा रामस्य पक्षम् आश्रितवती न तु सर्वदा रावणस्य पक्षम्। तयोर्मध्ये सामान्यरूपेण सा विहारम् अकरोत् इत्युक्ते किञ्चित् कालं यावत् रामस्य पक्षे किञ्चित् कालं यावत् रावणस्य च पक्षे राजलक्ष्मीः व्यहरत्। अतः द्वयोः अपि अन्तरा सामान्या इयं जयश्रीः अभूत् इति उच्यते। अत्र अग्रे गमनात् पूर्वं कश्चन साहित्यविशेषः अत्र वर्तते, व्याकरणविशेषः अपि अत्र वर्तते। उभौ अपि बिन्दु पश्यामः। सर्वप्रथमं साहित्यविशेषः, अत्र व्याख्यानेषु उत्प्रेक्षा अलङ्कारः उक्तः अस्ति। Now there is no obvious utpreksha alankar over here, but the way Vyakyanas express this is that ekasmat pakshat anyasmin pakshe पुनश्च अपरस्मात् पक्षात् प्रथमे पक्षे कः प्रविशति इति चेत् योद्धारः प्रायेण प्रविशन्ति. In today's world, people in politics, they will move from one party to another, come back to first party. परन्तु अत्र एतादृशं योद्धारः प्रविशन्ति. विभीषण is an example. He moved from one party to another. अनेनैव प्रकारेण योद्धुः सदृशी इयं राजलक्ष्मीः पक्षद्वयस्य मध्ये विहारं कृतवती. So an inanimate entity like Rajalakshmi is compared with the motion of a living being called a Sainika or the Yodha. अतः अत्र उत्प्रेक्षालङ्कारः अस्ति इति व्याख्यानेषु विषयः उच्यते। एकस्मात् पक्षात् अन्यस्मिन् पक्षे पुनश्च तस्मात् प्रथमपक्षे प्रविशतः योद्धुः सदृशी सा इत्युक्ते राजलक्ष्मीः पक्षद्वयस्य मध्ये व्यहरत्। अतः अत्र उत्प्रेक्षः अस्ति इति उच्यते। अयं साहित्यस्य विशेषः। इदानीं व्याकरणस्य विशेषं पश्यामः। अत्र अस्मिन् वाक्ये अन्तरा इति शब्दः प्रयुक्तः अस्ति। अन्तरा इत्युक्ते मध्ये। अन्तरा इति शब्दस्य योगे नित्यं द्वितीया प्रयुज्यते, प्रयोक्तव्या वा इति अन्तरा अन्तरेण युक्ते इति सूत्रेण उच्यते। अतः तत्र सिद्धान्तकौमुद्याम् उदाहरणं दत्तमस्ति। अन्तरा त्वां मां हरिः। हरि इज इन बिटवीन यू एंड मी। तव मम च मध्ये इत्यस्मिन् अर्थे अन्तरा इति शब्दः यदा प्रयुज्यते तदा तत्र द्वयोः अपि पक्षयोः द्वितीया विभक्तिः भवति, त्वां माम् अन्तरा। एवं सति अत्र अस्मिन् श्लोके द्वयोः इति षष्ठी द्विवचनं प्रयुक्तमस्ति। रामस्य रावणस्य च अन्तरा इति अर्थः अस्ति, न तु रामं रावणं च अन्तरा। अत्र द्वितीया विभक्तिः न प्रयुज्यते, अत्र षष्ठी विभक्तिः अस्ति। किमर्थम् इति चेत् अंडरस्टैंड दिस। अत्र अस्मिन् श्लोके अन्तरा इति शब्दस्य अर्थः मध्ये इति नास्ति। So Jayashri is not in between Rama and Ravana. It is switching places, sometimes in the Rama's paksha, sometimes in the Ravana's paksha. Ataha antara iti shabdaha atra madhye, in between ityasmin arthe prayuktaha nasti. Vijayashrihi madhyabhage nasti.
Unlike this particular example where Hari is physically in between you and me, Tadrisham atra Vijayashrihi madhyabhage nasti. The victory is not in the middle place. Apitu kadachit sa Ramasya sakashe, kadachit va Ravanasya sakashe asti. अतः अत्र अंतरा इति शब्दस्य भिन्नः अर्थः वर्तते. अर्थभेदस्य कारणात् अत्र अंतरांतरेण युक्ते इति सूत्रस्य प्रसक्तिः एव नास्ति. अतः अत्र सम्बन्धसामान्यस्य निर्देशार्थं द्वयोः इति षष्ठ्यन्तं रूपं प्रयुक्तम् अस्ति. So very interesting statement. You have an utpreksha alankara over here and you have the word antara used in a different sense. So Jaya Shrihi dvayoho api ityukte Ramasya Ravanasya cha antara samanya abhut. Kimartham samanya abhut? Why did it not choose one over another? Kimartham samanya abhut? Vikrama vyatiharena. विक्रमः इत्युक्ते पराक्रमः, व्यतिहारः इत्युक्ते परस्परं प्रति समान क्रिया, विनिमयः, doing the same action against each other is called vyatihara, vinimaya. For example, barter, I give 2 kgs of rice and in return I get 2 kgs of wheat or whatever. So doing a similar action against each other is called vyatihara. परस्परं प्रति समान क्रिया विनिमयः. अतः अस्य विक्रमस्य व्यतिहारः इत्युक्ते रामस्य यादृशः पराक्रमः तादृशैव रावणस्य अपि पराक्रमः आसीत्. रामेण रावणं प्रति अस्त्राणि क्षिप्त्वा यथा विक्रमः प्रदर्शितः तथैव विक्रमः रावणेन अपि रामं प्रति अस्त्राणि क्षिप्त्वा प्रदर्शितः. समानः पराक्रमः, तुल्यबलत्वम् उभयोः दृष्टम्. अतः कस्यापि विजयः सरलः नासीत्. अतएव जयश्रीः द्वयोः मध्ये सामान्या अभूत् इति उक्तमस्ति. अयं सर्वः विषयः कालिदासेन विक्रमव्यतिहारेण अत्र निर्दिष्टः वर्तते. इतोपि एकः विषयः. इदानीं विक्रमव्यतिहारेण इति शब्दः अस्माभिः दृष्टः. पूर्वम् अस्माभिः किं दृष्टं? द्वयोः अपि अन्तरा इति प्रयोगः दृष्टः. तत्र अन्तरा इति शब्दस्य योगे द्वितीया भवेत्, परन्तु द्वयोः इति षष्ठी अस्ति. तस्य कारणम् अपि दृष्टम्. तस्य स्पष्टीकरणम् अन्येन अपि एकेन प्रकारेण कर्तुं शक्यते. कथम् इति चेत् द्वयोः इति शब्दः अन्तरा इत्यनेन सह नैव अन्वेति, अपितु विक्रमव्यतिहारः इत्यनेन सह अन्वेति. अतः द्वयोः अपि विक्रमव्यतिहारेण, रामस्य विक्रमव्यतिहारः रावणस्य च विक्रमव्यतिहारः. अतः द्वयोः अपि विक्रमव्यतिहारेण जयश्रीः अन्तरा. Now it is clear that in between Rama and Ravana, so then those words are skipped from the sentence. शब्दाः एव न सन्ति चेत् विभक्त्याः चर्चाः अपि अप्रस्तुता. अतः द्वयोः अपि विक्रमव्यतिहारेण जयश्रीः अन्तरा सामान्या अभूत्. अनेन प्रकारेण द्वयोः अपि इति शब्दस्य अन्वयः अन्यत्र क्रियते. इत्युक्ते विक्रमव्यतिहारेण इत्यस्य स्थाने क्रियते तर्हि अपि अत्र व्याकरणस्य दोषस्य निवारणं भवति. वस्तुतः दोषः नास्ति, परन्तु यः कोऽपि संशयः अस्माकं मनसि उत्पद्यते, अन्तरा इत्यस्य योगे द्वितीया किमर्थं न प्रयुक्ता, तस्य अनेन प्रकारेण अपि स्पष्टीकरणं दातुं शक्यते. अग्रे गच्छामः. अस्माभिः किं किं दृष्टं? विक्रमव्यतिहारेण द्वयोः अपि अन्तरा जयश्रीः सामान्या अभूत्. इदानीम् अग्रे कालिदासेन एका उपमा दीयते. So same shloka we have already seen utpreksha. Now we are going to see upama in the same shloka. कीदृशी सामान्या अभूत् मत्तवार्णयोः वेदिः इव. Imagine a platform where two elephants having similar power are fighting. In that case, when these elephants are fighting, sometimes one elephant pushes the other elephant and goes a little ahead. Sometimes the other elephant pushes back the first and comes ahead. In all this fight, the land, the bhumi on which these two elephants are staying, comes under the control of first elephant at some point in time and other elephant at some point in time.
So when the first elephant pushes the other one, the land is temporarily under the control of the first elephant. When the second elephant comes ahead and pushes back the first, the land is now temporarily under the control of the second elephant. एतादृशं मत्तवारणयोः युद्धे वेदिः इत्युक्ते भूमिः यथा क्रमेण प्रत्येकं पक्षे गच्छति तथैव अत्र विजयश्रीः अपि किञ्चित् कालं यावत् रामस्य पक्षे किञ्चित् कालं यावच्च रावणस्य पक्षे विहारं कृतवती इति अत्र आशयः अस्ति. सो मत्त इत्युक्ते उन्मत्तः, वारणः इत्युक्ते गजः, गजो नागः कुञ्जरो वारणः करी इति अमरकोशे उच्यते. मत्तश्च असौ वारणः, मत्तवारणः, मदोन्मत्तः गजः, तस्य षष्ठी द्विवचनं गजद्वयं वर्तते. तौ कुत्र युद्धं कुरुतः? वेदिः. वेदिः इत्युक्ते भित्तिः, अ प्लेटफॉर्म. भित्ति doesn't mean wall, a platform, sthali. Vedi word is typically used to indicate a place where yajna is done, but here Kalidasa has used the word to indicate the place of the fight of elephants. So Vedihi ityukte sthali asyaha upari sthitva gajau yuddham kurutah द्वौ मत्तौ हस्तिनौ यदा परस्परेण सह युद्धं कुरुतः तदा वेदिः किञ्चित् कालं यावत् एकस्य पक्षे भवति किञ्चित् कालं यावत् अपरस्य पक्षे भवति इत्युक्ते एकेन किञ्चित् पराजिते सति सः पृष्ठतः गच्छति चेत् सा भूमिः अपरेण स्वीक्रियते ततश्च द्वितीयस्य किञ्चित् पराजये जाते सा भूमिः पुनः प्रथमस्य अधिकारे आगच्छति अनेन प्रकारेण इत्युक्ते यथा मदयुक्ताभ्यां हस्तिभ्यां मध्ये भूमिः सामान्यरूपेण विहरति तथैव रामरावणयोर्मध्ये विजयश्रीः अपि सामान्यरूपेण व्यहरत् इति अत्र आशयः अस्ति. So this is clearly उपमालङ्कार. उपमानं वेदिः इति उपमानम् अस्ति. उपमेयं विजयश्रीः. So bhumi is being transferred between the elephants. That's the upamana. So vedihi iti upamanam. Vijayashrihi iti upameyam. सामान्य धर्मः किमस्ति सामान्यत्वम् इत्येव सामान्य धर्मः इत्युक्ते कस्यापि पक्षस्य संपूर्णरूपेण आश्रयः न स्वीक्रियते किञ्चित् कालं यावत् एकस्मिन् पक्षे किञ्चित् कालं यावत् अपरस्मिन् पक्षे तादृशम् इत्युक्ते सामान्यत्वम् अयं सामान्य धर्मः उपमावाचक शब्दः तु इव इति श्लोके प्रयुक्तः अस्ति अनेन प्रकारेण अत्र अस्मिन् श्लोके उत्प्रेक्षालङ्कारः अपि वर्तते उपमालङ्कारः अपि वर्तते अन्वयः एतादृशः जयश्रीः विक्रमव्यतिहारेण द्वयोः अपि अन्तरा वेदिः मत्तवारणयोः इव सामान्या अभूत् रामरावणयोः तुल्यबलपराक्रमेण विजयश्रीः द्वयोर्मध्ये तथैव सामान्यरूपेण व्यहरत् यथा मदयुक्तयोः गजयोः मध्ये भूमिः सामान्यरूपेण विहरति विजयश्रीः किञ्चित् कालं यावत् रामस्य पक्षे अन्यस्मिन् काले च रावणस्य पक्षे अदृश्यत इति आशयः पुस्तके दत्तः अर्थः रामरावणयोः युद्धं तादृक् आसीत् यत् अन्यतरस्य विजयनिश्चयः दुष्करः अभूत् इति रघुवंशस्य 12 सर्गस्य 94तमः श्लोकः कृतप्रतिकृतप्रीतैः तयोर्मुक्तां सुरासुरैः परस्परशरव्राताः पुष्पवृष्टिं न सेहिरे पदच्छेदः कृतप्रतिकृतप्रीतैः तयोः मुक्तां सुरासुरैः परस्परशरव्राताः पुष्पवृष्टिं न सेहिरे I'm purposely not telling the essence of the shloka because it is all Yuddha's Varnanam and it's better if we actually learn it in the way Kalidasa wants us to learn. So Pratipadartham Pashyamaha Atra Kriyapadam Sehire negation asti na sehire na asahanta did not tolerate sahanam na krutavantaha iti ashayah सह इति धातोः
लिट् लकारस्य प्रथमपुरुषस्य बहुवचनमस्ति। सेहे, सेहाते, सेहिरे। न सेहिरे, they did not tolerate. के न सेहिरे, परस्परशरव्राताः। परस्परम इत्युक्ते अन्योन्यम, रिस्पेक्टिव, ईच अदर। शरः इत्युक्ते बाणः। सो परस्परस्य शराः, परस्परशराः, अन्योन्यस्य बाणाः। व्रातः इत्युक्ते समूहः, द ग्रुप्स ऑफ एरोज। सो परस्परशराणां व्राताः इत्युक्ते परस्परशरव्राताः। ते परस्परशरव्राताः न सेहिरे इत्युक्ते who did not tolerate, the banas did not tolerate. We are not saying vratan na sehire. We are not saying Rama and Ravana did not tolerate the banas. We are saying banas did not tolerate. परस्परशरव्राताः इति कर्तृपदमस्ति। परस्परस्य शराणां समूहः, the groups of arrows thrown by both Rama and Ravana, these arrows did not tolerate. What did these arrows not tolerate? परस्परशरव्राताः किं न असहन्त? तयोः मुक्तां पुष्पवृष्टिम्। तयोः इति सप्तमी द्विवचनमस्ति, not षष्ठी. It does not mean theirs, it means on them. So रामस्य रावणस्य च उपरि, नो चेत् बाणानाम् उपरि इति अपि वक्तुं शक्यते. सो सप्तमी द्विवचनमस्ति, रामस्य रावणस्य च उपरि मुक्ता इत्युक्ते त्यक्ता, क्षिप्ता इति आशयः। पुष्पवृष्टिं, पुष्पाणां वृष्टिः, पुष्पम् इत्युक्ते कुसुमं, वृष्टिः इत्युक्ते वर्षणम्। अतः रामस्य उपरि रावणस्य च उपरि पुष्पवृष्टिः काचित् अभवत्। We'll see more about that in the next part of this shloka. परन्तु काचित् पुष्पवृष्टिः अभवत्। एतां पुष्पवृष्टिं रावणस्य रामस्य च बाणाः नैव असहन्त। This is a typing mistake over here. सह इति आत्मनेपदी धातुः अस्ति। एतां पुष्पवृष्टिं रावणस्य रामस्य च बाणाः नैव असहन्त। See the order. रामस्य उपरि या पुष्पवृष्टिः अभवत्, तां पुष्पवृष्टिं रावणस्य बाणाः नैव असहन्त। Similarly, रावणस्य उपरि या पुष्पवृष्टिः जाता, तां पुष्पवृष्टिं रामस्य बाणाः नैव असहन्त। अतः ते बाणाः अन्योन्यस्य उपरि पतन्ति पुष्पाणि आकाशे एव शकलीकृतवन्तः. Understand what Kalidasa is saying? These arrows did not tolerate the flowers that were falling on Rama's and Ravana's heads. Who were throwing the flowers? We will see that in 2 minutes. परन्तु तत्र रामस्य उपरि रावणस्य च उपरि पुष्पवृष्टिः भवति स्म। तां पुष्पवृष्टिम् एते बाणाः नैव असहन्त इत्युक्ते एते बाणाः तस्याः पुष्पवृष्ट्याः इत्युक्ते तेषां पुष्पाणां नाशं कृतवन्तः इति आशयः। So there was pushpavrushti, flowers were being thrown on Rama and Ravana, and the banas thrown by Rama, they were destroying the flowers that were falling on Ravana. And in the same way, the banas thrown by Ravana were destroying the flowers thrown on Rama. Anena Ramasya Ravanasya cha banachalana kaushalam pradarshitam asti. So Rama and Ravana were throwing the arrows so skillfully that they were precisely aiming the flowers that were falling on the heads of each party, and they were destroying those flowers. So Banaha Pushpani Naiva Asahanta, typing mistake over here. Anena Ramasya Ravanasya cha Banachalana Kaushalam Pradarshitam Asti. इदानीम् अन्तिमः प्रश्नः, कथं पुष्पवृष्टिः जाता? केन मुक्तां पुष्पवृष्टिं ते परस्परशरव्राताः नैव असहन्त इति चेत् कृतप्रतिकृतप्रीतैः सुरासुरैः। केन पुष्पवृष्टिः कृता?
सुरासुरैः सुराः च असुराः च देवाः च राक्षसाः च. So the fight was being watched by devas and the rakshasas, and these devas and these rakshasas taihi pushpavrushtihi krita. Obviously the gods did the pushpavrushti on Rama, the asuras did the pushpavrushti on Ravana. कीदृशाः एते सुरासुराः? किं विशेषणं प्रयुक्तमस्ति? कृतप्रतिकृतप्रीताः, रामस्य रावणस्य च शौर्येण प्रसन्नाः जाताः. See how this word is derived. Kruta and pratikruta. Kruta means some action has been taken. Pratikruta means the action has been negated. So whatever action Rama was taking, Ravana was cancelling it. Whatever action Ravana was taking, Rama was cancelling it. So krutam cha pratikrutam cha iti kruta pratikrute कृतप्रतिकृताभ्याम प्रीताः. Like how in a cricket match, if a batsman scores something, then that party makes loud noise, and if say a bowler takes a wicket, then that party makes noise. Exactly in the same way, कृतप्रतिकृत प्रीताः कृतप्रतिकृताभ्याम प्रीताः ते सर्वे देवाः असुराः च. प्रत्येकं योद्धा इत्युक्ते राम एंड रावण स्वस्य अस्त्राणां प्रयोगं कृत्वा शत्रुपक्षस्य अस्त्राणां प्रतीकारं करोति स्म. रामस्य एतादृशेन पराक्रमेण देवाः प्रीताः, रावणस्य अपि तादृशेनैव पराक्रमेण राक्षसाः प्रीताः. एते सर्वे कृत प्रतिकृत प्रीताः सुरासुराः. एते कृत प्रतिकृत प्रीताः सुरासुराः पुष्पवृष्टिं कृतवन्तः. इत्युक्ते रामस्य पराक्रमेण प्रसन्नाः देवाः रामस्य उपरि, रावणस्य पराक्रमं दृष्ट्वा सन्तुष्टाः राक्षसाः रावणस्य उपरि पुष्पवृष्टिम् अकुर्वन्. एताः पुष्पवृष्टिः परस्परस्य पक्षस्य बाणाः नैव असहन्त. रामरावणाभ्यां त्यक्ताः बाणाः तानि पुष्पाणि आकाशे एव शकलीकृतवन्तः इति आशयः. So very loaded and very interesting shloka. अन्वयं पश्यामः. कृतप्रतिकृतप्रीतैः सुरासुरैः तयोः मुक्तां पुष्पवृष्टिं. Let me remind, तयोः is सप्तमी द्विवचनम्. तयोः मुक्तां पुष्पवृष्टिं परस्परशरव्राताः न सेहिरे. रामेण रावणेन च परस्परान् प्रति क्षिप्तैः अस्त्रैः प्रसन्नीभूताः ये देवाः राक्षसाः च तैः कृतां पुष्पवृष्टिं रामस्य रावणस्य च बाणाः नैव असहन्त. ते बाणाः पुष्पाणि आकाशे एव अनाशयन् इति अर्थः. That asahyanta is all wrong. At 3 or 4 places I have written it should be asahanta. पुस्तके दत्तः अर्थः उभाभ्याम् अपि रामरावणाभ्यां कृतप्रतिकृतैः देवदानवाः स्वस्वपक्षश्लाघनपुरस्सरं सन्तुष्टाः सन्तः पुष्पवृष्टिम् अकुर्वन्. परन्तु रामरावणप्रयुक्ताः शराः उभयैः सुरासुरैः सृष्टां पुष्पवृष्टिं परस्परं न्यवारयन् इव अन्यतरजयाय दृढसङ्कल्पौ इति भावः. रघुवंशस्य 12 सर्गस्य 95तमः श्लोकः. अयः शङ्कुचितां रक्षः शतघ्नीमथ शत्रवे हृतां वैवस्वतस्येव कूटशाल्मलिमक्षिपत्. पदच्छेदः. अयः शङ्कुचिताम् एकं पदमस्ति. अयः शङ्कुचितां रथः शतघ्नीम् अथ शत्रवे हृतां वैवस्वतस्य इव कूटशाल्मलिम् अक्षिपत्. किं क्रियापदम्? अक्षिपत्. लङ्लकारस्य रूपमस्ति क्षिप्तवान् त्यक्तवान् थ्र्यु इति आशयः. कः अक्षिपत्?
रक्षः अयशङ्कुचितां रक्षः रक्षस् इति सकारान्त नपुंसकलिङ्गशब्दः तस्य प्रथमैकवचनं रक्षः राक्षसः रावणः इति अत्र आशयः सो रावण थ्रू समथिंग ऑब्वियसली कुत्र शत्रवे रामं प्रति शत्रुः इत्युक्ते अरिः अस्मिन् संदर्भे रामः रामस्य कृते रामं प्रति रावणः किञ्चित् अक्षिपत् सो रावण थ्रोज सम पावरफुल अस्त्र ऑन रामा इति अत्र आशयः अस्ति किम् अक्षिपत् शतघ्नीम् एकम गदा सदृशम शस्त्रम अस्ति so essentially imagine a gada but instead of having that sphere or circle on the top thousands of pointed spikes are present all over that sphere that's called shatagni so kinchana gada sadrusham shastram etad astram एकस्मिन् एव समये शतं हन्ति अतः शतघ्नी इति तस्य नाम शतं हन्ति इति शतघ्नः शत इति एकवचने एव अस्ति सो दिस शतान इज टाइपिंग मिस्टेक ऑन द स्लाइड शतं हन्ति इति शतघ्नः तत्र स्त्रीत्वे शतघ्नी इति तस्य अस्त्रस्य नाम तस्यैव अस्त्रस्य अत्र वर्णनं कृतमस्ति कीदृशी इयं शतघ्नी अयशङ्कुचिता Ayashankuchita exactly means what I described just now. The spikes or spines are present all over that particular weapon. So ayaha ityukte lohaha, metal or iron. Shankuhu ityukte kantakaha, sthanuhu, shalyam, nails, pointed ends, spines, iti arthaha. Ayashankuhu, those pointed ends were made of loha. अयसः शंकुः लोहस्य कंटकाः तैः चिता चिता इत्युक्ते आकीर्णा व्याप्ता completely covered so अयः शंकुचिता this is not sankuchita okay this is shankuchita अयः शंकुचिता इत्युक्ते अयः शंकुभिः चिता रावणस्य शतघ्नी लोहस्य शंकुभिः व्याप्ता आसीत् the weapon was similar to gada but it had pointed iron spikes all over it and this shatagni word is also seen in one of the koshas not in the amara kosha some other kosha so shatagni tu chatustala लोहकंटक संचिता सो लोहकंटक संचित इत्युक्ते समुदाय लोहकंटकस्य समुदायः यत्र अस्ति तस्य आयुधस्य नाम शतघ्नी इति दत्तमस्ति इति अत्र कोशे उच्यते एतादृशं शतघ्नी इत्याख्यम् अस्त्रं रावणः रामस्य उपरि न्यक्षिपत् कथं सः अक्षिपत् almost the entire second line वैवस्वतस्य हृतां कूटशाल्मलीम् इव क्रमेण पश्यामः वैवस्वतः इत्युक्ते सूर्यस्य पुत्रः यमः कथम अयं शब्दः सिद्ध्यति विवस्वान् इत्युक्ते सूर्यः विवस्वत् इति प्रातिपदिकं तस्य पुत्रः सो वैवस्वतः इत्युक्ते सूर्यपुत्रः यमः तस्य हृता कदाचित् इत्युक्ते दिग्विजयस्य समये रावणेन यमात् एकम् अस्त्रं हृतम् आसीत् तस्य अस्त्रस्य किं नाम कूटशाल्मली इति तस्य अस्त्रस्य नाम so a particular weapon that ravana took stole from yama the name of that weapon is kootashalmali what is the purpose of this kootashalmali पापी जनेभ्यः यातनां दातुं यमेन अस्य अस्त्रस्य प्रयोगः क्रियते स्म अतएव यातनातरुः इति अपि अस्य अस्त्रस्य अन्यत् नाम अस्ति अस्य अस्त्रस्य प्रहारेण महत्यः यातनाः भवन्ति इति अत्र सन्दर्भः so this is not the astra that ravana is throwing we are just using a comparison iva iti shabdah asti कस्मिंश्चित् काले रावणेन यमात् कूटशाल्मली नो चेत् यातनातरुः इत्याख्यं किञ्चित् अस्त्रं हृतम् आसीत्
यदि रावणः तदेव अस्त्रं क्षिपेत् तर्हि कथं परिणामः भविष्यति? तादृशः एव परिणामः यस्य तत् शतघ्नी इत्याख्यम् अस्त्रं रावणः अक्षिपत् इति आशयः। यथा वैवस्वतस्य हृता कूटशाल्मलिः दिशु बिर्हस्व शत्रोः उपरि क्षिप्येत तथैव रावणः शतघ्नीम् अपि अक्षिपत् इति आशयः। Now again, this doesn't look like, but it is उत्प्रेक्षा. किमर्थम् उत्प्रेक्षा अस्ति? शतघ्न्याः क्षेपणम् इति साक्षात् यमस्य एव क्षेपणम्, as if Ravana threw Yama on Rama इति आशयः. नो चेत् as if Ravana threw Yatana Taru, a tree full of pain, on Rama iti ashayah. So again, this is all the Vyakhyanas have described. So Kuta Shalmalyaha Kshepanam ityukte Yamasya eva Kshepanam no chet Yatana Taroho eva Kshepanam. Ravanena Kshiptam Shataghinim Drushtva तेन इत्युक्ते रावणेन साक्षात् यमः क्षिप्तः अस्ति, साक्षात् यातनातरुः क्षिप्तः अस्ति इति दृश्यते स्म। अतः रावणः शतघ्नीं कथम् अक्षिपत्? As if he is throwing the Kutashalmali, as if he is throwing the Yatana Taru, which actually means as if he is throwing Yama. So Vaivaswatasya Hrutam Kutashalmalim iva रावणः शतघ्नीम् अक्षिपत् इति अत्र अर्थः वर्तते। अन्वयं पश्यामः। रक्षः अयशङ्कुचितां शतघ्नीं वैवस्वतस्य हृतां कूटशाल्मलिम् इव शत्रवे अक्षिपत्। रावणः लोहकण्टकैः परिवृतं शतघ्नी इत्याख्यं शस्त्रं रामं प्रति अक्षिपत्। तत् दृष्ट्वा यमस्य हृतः कूटशाल्मलिः इत्याख्यः यातनातरुः एव रावणेन क्षिप्तः इति अभासत। पुस्तके दत्तः अर्थः। रावणः लोहकण्टककीलितं शतघ्नी नामकम् आयुधविशेषं दिग्विजयकाले अपहृतां यमस्य गदाम् इव रामस्य उपरि प्राक्षिपत् इति। रघुवंशस्य 12 सर्गस्य 96तमः श्लोकः। राघवो रथमप्राप्तां तामाशां च सुरद्विषाम् अर्धचन्द्रमुखैर्बाणैः चिच्छेद कदलीसुखम्। इदानीं पूर्वस्मिन् श्लोके रावणेन शतघ्नी इत्याख्यं यद् अस्त्रं क्षिप्तम् आसीत् तस्य रामेण नाशः कृतः इति अत्र आशयः वर्तते। राघवः रथम् अप्राप्तां ताम् आशां च सुरद्विषाम् अर्धचन्द्रमुखैः बाणैः चिच्छेद कदलीसुखम्। किं क्रियापदम्? चिच्छेद। लिट् लकारस्य प्रथमपुरुषैकवचनं छिद इति धातुः। अच्छिनत्, छिन्नवान्, अनाशयत्, he broke it apart. कः चिच्छेद? Obviously राघवः, रामः। राघवः किं चिच्छेद? ताम् इत्युक्ते शतघ्नी इत्याख्यां शक्तिं सः चिच्छेद। He broke that astra which was thrown by Ravana. कीदृशी इयं शतघ्नी शक्तिः? रथम् अप्राप्ताम्। रथम् इत्युक्ते स्यन्दनं, रथः इति पुल्लिङ्गे अस्ति। अप्राप्ता इत्युक्ते न प्राप्ता, it did not even reach Rama. So रावणेन त्यक्ता शतघ्नी रामस्य रथं प्रति आकाशमार्गेण गच्छन्ती आसीत्। तस्मिन् एव समये रामः ताम् अनाशयत्। सा शक्तिः रामस्य रथं नैव प्राप्तवती इति आशयः। Killed in the air. ताम रथम अप्राप्तां राघवः चिच्छेद। राघवः इतोपि किं चिच्छेद? See how beautifully Kalidasa puts this. Not just that Shakti,
But along with that Shakti, Rama also killed the hope of the Rakshasas. So Rakshasas had a lot of hope that Ravana is as if throwing Yama on Rama. So now Rama is guaranteed to die. And at that moment, Rama kills that Shakti, and therefore it kills the hopes of all those thousands of Rakshasas. So Raghavaha itopi kim chichcheda suradvisham asham chichcheda. Suradvish ityukte Rakshasaha suran dveshti. षकारान्तः पुल्लिङ्गशब्दः सुरद्विट् इति प्रथमैकवचनं, षष्ठी बहुवचनं सुरद्विषाम् इति. रामः सुरद्विषाम् आशाम्, आशा इत्युक्ते मनोरथः, आकाङ्क्षा, तृष्णा, युद्धदर्शनार्थं ये आगताः राक्षसाः तेषां मनसि अनया शतघ्न्या रामः हनिष्यते इति आशा आसीत्. परन्तु शतघ्न्याः नाशं कृत्वा रामः राक्षसानाम् आशायाः अपि नाशमेव अकरोत् इति अत्र आशयः. अतः उक्तमस्ति राघवः रथम् अप्राप्तां ताम् इत्युक्ते शतघ्नीं तथा च सुरद्विषाम् आशां चिच्छेद. केन चिच्छेद? अर्धचन्द्रमुखैः बाणैः. बाणस्य वर्णनं कृतमस्ति. अर्धः च असौ चन्द्रः, अर्धचन्द्रः. अर्धः इत्युक्ते अपूर्णः, खण्डितः. चन्द्रः इत्युक्ते चन्द्रमाः. अर्धचन्द्रमुखम् इत्युक्ते अर्धचन्द्रः इव मुखं यस्य. How an ardhachandra appears, exactly like that the front portion of the bana was visualized. अतः अर्धचन्द्रः इव मुखम् अस्य, सः अर्धचन्द्रमुखः. अत्र मुखम् इति शब्दस्य अर्थः अग्रभागः. सामान्यरूपेण वदनम् इति, परन्तु अस्मिन् सन्दर्भे अग्रभागः इति स्वीक्रियते. बाणस्य अग्रभागः अर्धचन्द्रसदृशः आसीत्. तादृशेन बाणेन रावणः शतघ्न्याः इत्युक्ते तस्याः शक्तेः नाशं कृतवान् इति आशयः. सो राघवः रथम् अप्राप्तां ताम् अर्धचन्द्रमुखैः बाणैः चिच्छेद. And the last word is remaining. Katham chiच्छेद? Kadali sukham chiच्छेद. Kadali sukham iti atra kriya visheshanam asti. This is a kriya visheshana. Kriya visheshanas are always used in napumsakalinga dvitiya ekavachan, and therefore kadali sukham iti prayogaha kriyate. What is the meaning of this word kadali sukham? Saralataya sukhena prayasam vina iti arthah asti. Kadali ityukte banana. How is the cutting of banana extremely easy? If you take any other fruit, apple, pear, or whatever, coconut, or whatever, mango, as compared to any of those fruits, cutting banana is extremely easy. तादृशं सौलभ्येन रामः शतघ्नीम् अनाशयत् इति आशयः अस्ति. सो कदली सुखम इत्युक्ते कदलीवत् सुखम, कदलीं छिनत्ति इत्येव सुखम. अत्र केवल समासः, सुप् सुपा समासः अस्ति. इत्युक्ते तत्पुरुषः बहुव्रीहि इत्येतेषु नियमेषु अस्य समासस्य ग्रहणं न भवति. केवलं सः सुपा इति सूत्रेण अत्र समासः क्रियते. कदलीवत् सुखम इति समास विग्रहः. यथा कदल्याः छेदनं सुखकारकं तत्र न कश्चन क्लेशः वर्तते, तथैव रामेण शतघ्न्याः छेदनं कृतम् इति आशयः. All that has been put up by saying रामः कदली सुखम इत्युक्ते ससुखम शतघ्नीं चिच्छेद. शतघ्नी छेदन क्रियायां कदली छेदन सदृशम एव सुखम आसीत् इति अत्र आशयः वर्तते. अन्वयं पश्यामः. रथम् अप्राप्तां तां सुरद्विषाम् आशां च राघवः अर्धचन्द्रमुखैः बाणैः कदली सुखं चिच्छेद. रावणेन मुक्तां शतघ्नीं स्वरथप्राप्तेः पूर्वम् एव रामः अर्धचन्द्राकारैः बाणैः बहु सरलतया कदलीछेदनसदृशम् इव अनाशयत्.
एतादृशं कृत्वा सः राक्षसानां विजयस्य आशाम् अपि ननाश। पुस्तके दत्तः अर्थः, रामः रथम् अप्राप्ताम् एव तां रावणप्रयुक्तां शतघ्नीम् अर्धचन्द्रमुखैः बाणैः अच्छिनत्। एवं रक्षसां विजयाशा अपि छिन्ना आसीत् इति।